ॐ नमो भगवते वासुदेवाय। तृतीयस्कन्धः अथ षड्विंशतितमोऽध्यायः। श्रीभगवानुवाच अथ ते सम्प्रवक्ष्यामि तत्त्वानां लक्षणं पृथक् यद्विदित्वा विमुच्येद पुरुषप्राकृतैर्गुणैः। ज्ञानं निःश्रेयसार्थाय पुरुषस्यात्मदर्शनं यदाहुर्वर्णये तत्ते हृदयग्रन्थिभेदनम्। अनादिरात्मा पुरुषो निर्गुणप्रकृते परः प्रत्यग्धामा स्वयं ज्योतिर्विश्वं येन समन्वितं स एष प्रकृतिं सूक्ष्मां दैवीं गुणमयीं विभुः यदृच्छयैवोपगता अभ्यपत्यदलीलया गुणैर्विचित्रा सृजतीं स्वरूपा प्रकृतिं प्रजाः विलोक्य मुमुखे सद्य स इह ज्ञानगूहया एवं पराभिध्यानेन कर्तृत्वं प्रकृते पुमान् कर्मसु क्रियमाणेषु गुणैरात्मनि मन्यते तदस्य संसृतिर्बन्धः पारतन्त्रं च तत्कृतं भवत्यकर्तुरीशस्य साक्षिणो निर्वृतात्मनः कार्यकारणकर्तृत्वे कारणं प्रकृतिं विदुः भोक्तृत्वे सुखदुःखानां पुरुषं प्रकृते परं देवहूतिरुवाच प्रकृते पुरुषस्यापि लक्षणं पुरुषोत्तम ब्रूहि कारणयोरस्य सदसच्च यदात्मकं श्रीभगवानुवाच यत्तत्त्रिगुणमव्यक्तं नित्यं सदसदात्मकं प्रधानं प्रकृतिं प्राहुर् अविशेषं विशेषवत् पञ्चभिः पञ्चभिर्ब्रह्म चतुर्भिर्दशभिस्तदा एतच्चतुर्विंशतिदं गणं प्राधानिकं विदुः महाभूतानि पञ्चैव भूरापोऽग्निर्मरुर्नभः तन्मात्राणि च तावन्ति गन्धादीनि मतानि मे इन्द्रियाणि दश श्रोत्रं त्वक्दृश्यः सननासिकाः वाक्करौ चरणौ म्रेढं पायुर्दशम उच्यते मनोबुद्धिरहङ्कार चित्तम् इन्द्रियन्तरात्मकं चतुर्धा लक्ष्यते भेदो वृत्त्या लक्षणरूपया एतावानेव संख्यातो ब्रह्मणः सगुणस्य सन्निवेशो मया प्रोक्तो यकालः पञ्चविंशकः प्रभावं पौरुषं प्राहुः कालमेके यदो भयम् अहङ्कारविमूढस्य कर्तुप्रकृतिमीयुषः प्रकृतेर्गुणसाम्यस्य निर्विशेषस्य मानवी चेष्टा यतः स भगवान् काल इत्युपलक्षितः अन्तःपुरुषरूपेण कालरूपेण यो बहिः समन्वेत्येष सत्त्वानां भगवानात्ममायया दैवाक्षुभिदधर्मिण्यां स्वस्यां योनौ परपुमान् आदत्तवीर्यं सासूद महत्तत्त्वं हिरण्मयं विश्वमात्मगतं व्यञ्जन् कूटस्थो जगदङ्कुरः स्वतेजसा पिबन्तीभ्राम् अम्बप्रस्वापनं तमः यत्तत् सत्त्वगुणं स्वच्छं शान्तं भगवतः पदं यदाहुर्वासुदेवाख्यं चित्तं तन्महदात्मकं स्वच्छत्वमविकारित्वं शान्तत्वम् इति चेतसः वृत्तिभिर्लक्षणं प्रोक्तं यदापां प्रकृतिः परा महत्तत्त्वाद्विकुर्वाणात् भगवद्वीर्यसम्भवात् क्रियाशक्तिरहङ्कार स्त्रीविधः समपद्यत वैकारिकस्तैजसश्च तामसश्च यदो भवः मनश्चन्द्रियाणां च भूतानां महतामपि सहस्रशिरसं साक्षात् अनन्दं प्रचक्षते सङ्घर्षणाख्यं पुरुषं भूतेन्द्रियमनोमयं कर्तृत्वं करणत्वं च कार्यत्वं चेदि लक्षणं शान्तघोरविमूढत्वम् इति वा स्यादहं कृतेः वैकारिका विद्कुर्वान् आत्मसत्त्वदमाजयाद यत्सङ्कल्पविकल्पाभ्यां
वर्तते कामसम्भवः यद्विद्दुर्ह्यनिरुद्धाख्यं हृषीकाणामधीश्वरं शारदेन्दीवरश्यामं सम्राध्यं योगिभिः शनैः तैजसा तु विकुर्वाणात् बुद्धितत्त्वमभूत्सति द्रव्यस्फुरणविज्ञानम् इन्द्रियाणामनुग्रहः संशयोत विपर्यासो निश्चयस्मृतिरेव च स्वाप इत्युच्यते बुद्धेर्लक्षणं वृत्तिदः पृथिक् तैजसान्द्रियणानेव क्रियाज्ञानविभागशः प्राणस्य हि क्रियाशक्तिर्बुद्धिर्विज्ञानशक्तिदां तामसा च विकुर्वाणात् भगवद्वीर्यचोदितात् शब्दमात्रमभूत्सामन्नः श्रोत्रं तु शब्दगम् अर्थाश्रयत्वं शब्दस्य द्रष्टुर्लिङ्गत्वमेव च तन्मात्रत्वं च नभसो लक्षणं कवयो विदुः भूतानां छिद्रजादृत्वं बहिरन्तरमेव च प्राणेन्द्रियात्मधिक्ष्ण्यत्वं नभसो वृत्तिलक्षणं नभः शब्दतन्मात्रात् कालगत्या विकुर्वतः स्पर्शोद्भवतत्तो वायुत् त्वत्स्पर्शस्य च संग्रहः मृदुत्वं कठिनत्वं च शैत्यमुष्णत्वमेव च एतत् स्पर्शस्य स्पर्शस्त्वं तन्मात्रत्वं नभस्त्वतः चालनं व्यूकनं प्राप्तिर्नेतृत्वं द्रव्यशब्दयोः सर्वेन्द्रियाणामात्मतत्त्वं वायो कर्माभिलक्षणं वायोश्च स्पर्शश्च तन्मात्रा ध्रुपं दैवेरितादभूत् समुत्थितं ततश्चेश्च चक्षुरूपोऽवलम्बनं द्रव्याकृतित्वं गुणता व्यक्तिसंस्थात्वमेव च तेजस्त्वं तेजसद्धास्त्वि रूपमात्रस्य व्यक्तयः द्योतनं पापनं मदं हिदमब्दनं तेजसो वृत्तयस्त्वेता शोषणं शुत्तुडेव च रूपं मात्रा द्विकुर्वाणात् तेजसो दैव चोदितात् रसमात्रमभूतात् दम्भो जिह्वारसग्रहः कषायो मधुरस्तिक्तः कड्वम्ल इति नैगता भौतिकानां विकारेण रस एको विभिद्यते क्लेदनं पिण्डनं तृप्तिः प्राणनाप्यायनोन्दनं तावापनोदो भूयस्त्वम् अभ्भसो वृत्तयस्त्विमाः रसमात्रा द्विकुर्वाणां दम्भो दैव चोदितात् गन्धमात्रमभूत्स्मादात् पृथ्वीकोरस्तु गन्धकः करं वपूति सौरभ्य शान्तो ग्लाम्लादिपृथक् द्रव्यावय वैषम्यात् गन्ध एको विभिद्यते भावनं ब्रह्मणस्थानं धारणं सद्विशेषणं सर्वसत्त्वगुणोद्भेदः पृथिवीवृत्तिलक्षणं नभो गुणविशेषोऽर्थो यस्य तच्छ्रोत्रमुच्यते वायोर्गुणविशेषोऽर्थो यस्य तत्स्पर्शनं विदुः तेजो गुणविशेषोऽर्थो यस्य तच्चक्षुरुच्यते अम्बो गुणविशेषोऽर्थो यस्य तद्रसनं विदुः भूमेर्गुणविशेषोऽर्थो यस्य सख्राण उच्यते परस्य दृश्यते धर्मो ह्यपस्रस्मिन् समन्वयात् अधो विशेषो भावानां भूमावेवोपलक्ष्यते एतान्यः संहत्य यदा महदानीनि सप्त वै कालकर्मगुणोपेतो जगदादिरुपाविशत् ततस्तेनानुविद्येभ्यो युक्तेभ्यो नमचेतनम् उद्धितं परपुरुषो यस्मात् उदितस्तदसौ विराड् एकदण्डं विशेषाख्यं क्रमवृद्ध्यैर्दशोत्तरैः तोयादिभिः परिवृतं प्रधानेनावृतैर्बहिः यत्र लोकविदानोऽयं रूपं भगवतो हरिः हिरण्मया दण्डकोशादुद्धाय सलिलेशयात् तमाविश्य महादेवो बहुधा निर्भिदेवेदकं निरभिद्यतास्य प्रमदं मुखं वाणी तदोऽभवत् वाण्या वह्निरधो नासे प्राणोतो क्रोण एतयोको क्राणाद्वायुरभिद्येता अक्षणी चक्षुरेतयोको तस्मात् सूर्यो व्यभिद्येतां कर्णौ श्रोत्रं सदो दिशक निर्विभेदविराजस्त्व ग्रोमश्वादयस्तदः तद औषधयश्चासन् शिष्णं निर्बिबिदे तदः रेतस्तस्मादाप आसन्निरभिद्यत वै गुदं गुदादपानोपाना च
मृदुर्लोकभयङ्करः हस्तौ च निरभिद्येताम् बलं ताभ्यां तदस्वराट् पादौ च निरभिद्येतां यदिस्ताभ्यां तदो हरिः नाड्योऽस्य निरभिद्यन्त ताभ्यो लोकितमावृतं नद्यस्ततः समभव न दूरं निरभिद्यत क्षुत्पिपासे ततस्यातां समुद्रस्त्वेतयोरभूत् अधास्य हृदयं भिन्नं हृदयान्मन उत्थितं मनश्चन्द्रमा जातो बुद्धिर्बुद्धेर्गिरां पतिः अहङ्कारस्तदो रुद्र चित्तं चैतन्यत्तदोऽभवत् एते ह्यभ्यद्धिता देवा नैवास्योतापने शकन् पुनराविवशुखानि तमुत्थापयितुं क्रमात् वह्निर्वाजामुखं भेजे नोदतिष्ठत्तदा विराट् ह्रोणेन नासिके वायुर्नोदतिष्ठत्तदा विराट् अक्षणी चक्षुषादित्यो नोदतिष्ठतदा विराट् श्रोत्रेण कर्णौ च दिशो नोदतिष्ठत्तदा विराट् त्वचं रोमभिरोषद्यो नोदतिष्ठत्तदा विराट् रेतसा शिश्नमाप्तस्तु नोदतिष्ठत्तदा विराट् गुदं मृत्युरपानेन नोदतिष्ठत्तदा विराट् हस्ताविन्द्रो बलेनैव नोदतिष्ठत्तदा विराट् विष्णुर्गत्येव चरणौ नोदतिष्ठत्तदा विराट् नाडिर्नद्यो लोहितेन नोदतिष्ठत्तदा विराट् क्षुत्रुद्भामुदरं सिन्धुर्नोदतिष्ठत्तदा विराट् हृदयं मनसा चन्द्रो नोदतिष्ठत्तदा विराट् बुद्ध्या ब्रह्मापि हृदयं नोदतिष्ठत्तदा विराट् रुद्रोऽभिमत्या हृदयं नोदतिष्ठत्तदा विराट् चित्तेन हृदयं चैत्य क्षेत्रज्ञप्राविशद्यदा विराट् तदैव पुरुष सलिलादुदतिष्ठदः यदा प्रसुप्तं पुरुषं प्राणेन्द्रियमनोधियः प्रभवन्ति विनायेन नोतापयितुमोजसा तस्मिन् प्रत्यगात्मानं धिया योगप्रवृत्तया भक्त्या विरक्त्या ज्ञानेन विविच्यात्मनि चिन्तयेत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलेयतत्त्व समामाग्नेय षड्विंशतितमोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरु भगवन् नमस्ते।